श्री इन्द्राक्षीस्तोत्रं ध्यानं नेत्राणां दशिभिषतैः परिवृता मच्छुक्रचर्माम्बरा हेमाम्बां महतीं विलम्बितशिखा मा मोक्तकेशान्वितां घण्टामण्डितपादपद्मयुगलां नागेन्द्रकुम्भस्तिनीम् इन्द्राक्षीं परिचिन्तयामि मनसा द्विजभुजां देवीं पीतवस्त्रद्वयान्वितां वामहस्ते वज्रधरां दक्षिणेन वरप्रदाम् इन्द्राक्षीं सह युवतीं नानालङ्कारभूषितां प्रसन्नवदनां भोजाम् अप्सरोगणसेवितां श्रीन्द्र उवाच इन्द्राक्षी नाम सा देवी दैवते समुदाः गौरी शाकाम्भरीदेवी दुर्गानां नीति विसृता नित्यानन्दे निराहारे निष्कलायै नमोऽस्तु ते महादेवी चिन्नघण्टा महातभा। सावित्री च गायत्री च ब्रह्मणि ब्रह्मवादिनी नारायणी भद्रकाली रुद्राणी कृष्णपिङ्गला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी मेघस्वना सहस्राक्षी विकटाङ्गी जडोदरी महोदरी मुक्तकेशी घोररूपा महाबला अजिताभद्रदानन्ता रोगहन्त्री शिवप्रिया शिवदूती कराळी च प्रत्यक्षा परमेश्वरी इन्द्राणी इन्द्ररूपा च इन्द्रशत्रुपलायिनी सदा सम्मोहिनी देवसुन्दरी भुवनेश्वरी एकाक्षरी परब्रह्मी स्थूलसूक्ष्मा प्रवर्धिनी रक्ताक्षी रक्तदन्ता च रक्तमाल्याम्बरा परा महिषासुरसंहर्ती चामुण्डा सप्तमातृका वाराही नारसिंही च भीमा भैरववादिनी नन्दा च रक्तदन्ता च चक्रधारा विभूषिता श्रुतिस्मृतिर्दृतिर्मेधा विद्यालक्ष्मी स सरस्वती अनन्ता विजयापर्णा मानस्थोका पराजिता भवानी पार्वती दुर्गा हायमावच्चाम्बिका शिवा शिवा भवानी रुद्राणी शङ्करार्धशरीरिणी से नित्या सकलकल्याणी सर्वैश्वर्यप्रदायिनी दाक्षायिणि पद्महस्ता भारती सर्वमङ्गला कल्याणी जननी दुर्गा सर्वदुर्गतिनाशिनी इन्द्राक्षी सर्वभूतेसि सर्वरूपा मनोन्मनी मृत्युञ्जया महामाया महामङ्गलदायिनी ऐरावता गजारूढा वज्रहस्ता वरप्रदा त्रिपाद् भस्मा प्रहरण त्रिशिर रक्तलोचना भस्मायुधा विद्महे रक्तनेत्राय धीमहि त्रिशिरस्कन्धाय तन्नो ज्वरहरप्रचोदयात् ईश्वर अर्धाङ्गनिलय विदुबिम्बानिभानन सर्वरोगप्रशमनि सर्वमृत्युविनाशिनि अपवर्गप्रदारम्य आयुरारोग्यदायिनि इन्द्रादिदेवसंस्तुत्या इहा मूत्रफलप्रदा इच्छाशक्तिस्वरूपा च गजवक्त्रादिजन्मभुः ऐन्द्रादिदेवी महाकाली महालक्ष्मीर्नमोऽस्तु ते एतैर्नामपदैर्दिव्यैः स्तुता सक्रेण धीमता ज्वरं मृत्युं ज्वरं घोरं ज्वलन्ति ज्वरनाशिनी यया आपस्मरकुष्ठादि तापज्वरनिवारणं चोरव्याघ्रभयं तत्र शीतज्वरनिवारणं शतमावर्तयेद्वस्तु उच्यते व्याधिबन्धनात् आवर्तयन् सहस्रं तु लभते वाञ्छितं फलं स्तोत्रमिदं पुण्यं जपेत् आयुष्यवर्धनं నాయ చ రోగాణ అపమృత్యుహరాయమంగల శివే సర్వార్ధసాధికే శేత్రే దేవి నారాయణి నమోస్ నారాయణీ నమోస్ నారాయణీ నమోస్